हरण रमण वमनादिभिः अखिलं भुवनं कलयसि भोः स्वामिन्। हरण रमण वमनादिभिः अखिलं भुवनं कलयसि भोः स्वामिन्। वाराणस्यां सततं वाराणस्यां सततं वाञ्छितफलदोषिनं न भक्तानां। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। नीलमोहनकायमीशं निखिलवृजिनविनाशकम्। नीलमोहनकायमीशं निखिलवृजिनविनाशकम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। शङ्कर भ्रुकुटीसमूर्धव शाम्भवज्ञस्वरूपम्। शङ्कर भ्रुकुटीसमूर्धव शाम्भवज्ञस्वरूपम्। पङ्कजोद्धव मुख्यवन्दित पादपीठमनामयम्। पङ्कजोद्धव मुख्यवन्दित पादपीठमनामयम्। पङ्कजोद्धव मुख्यवन्दित पादपीठमनामयम्। किङ्करीकृतलोकपालम् किङ्किणीकृतशब्दजालम्। किङ्करीकृतलोकपालम् किङ्किणीकृतशब्दजालम्। सङ्कटादिकशोकनाशम् सौम्यघोरोभयस्वरूपम्। सङ्कटादिकशोकनाशम् सौम्यघोरोभयस्वरूपम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। कालभैरवमाश्रयेऽहं काशिका सम्पालकम्। भीमशासनमतिक्रूरं भीतिनाशकमतिदयाळुम्। भीमशासनमतिक्रूरं भीतिनाशकमतिदयाळुम्। तमसान्तकमादिमानन्दादि भैरवरूपमनघम्। तमसान्तकमादिमानन्दादि
असान्तकमादिमानन्दादि भैरवरूपमनघम् सोमशोभित जटाभारम् सोमशोभित जटाभारम् शूलकर त्वां प्रपन्नोऽहम् सोमशोभित जटाभारम् शूलकर त्वां प्रपन्नोऽहम् मामनन्यगतिं महाबल महितकृपया पालय महाबल महितकृपया पालय कालभैरवमाश्रये कासिका सम्पालकम् कालभैरवमाश्रये कासिका सम्पालकम् रुरुकपालोन्मत्तभीषण क्रोधचण्डसिताङ्गाः रुरुकपालोन्मत्तभीषण क्रोधचण्डसिताङ्गाः हरवटुक संहार सम्मोहन कृतया स्वमेव हरवटुक संहार सम्मोहन कृतया स्वमेव निरवधिक कारुण्यमूर्ते निरुपमं त्वां प्रणम्य निरवधिक कारुण्यमूर्ते निरुपमं त्वां प्रणम्य वरमः काशी क्षेत्रे वसाम्यनिशं षण्मुखावन वरमः काशी क्षेत्रे वसाम्यनिशं षण्मुखावन कालभैरवमाश्रये कासिका सम्पालकम् कालभैरवमाश्रये कासिका सम्पालकम् नीलमोहनकायमीशं निखिलवृजिनविनाशकम् नीलमोहनकायमीशं निखिलवृजिनविनाशकम् कालभैरवमाश्रये कासिका सम्पालकम् कालभैरवमाश्रये कासिका सम्पालकम् Fantastic. Excellent. Tanvi, Sanjana. Excellent, Nanna. అసలు చాలా బాగా పాడావు. యూ హ్యావ్ ఎ బ్రైట్ ఫ్యూచర్. చాలా బాగుంది. వెరీ నైస్. గాడ్ బ్లెస్ యూ. సంజన చాలా చక్కగా పాడావు. ఆశాంతం మేము అనుభవించాము. అపూర్వ రాగాన్ని ఎందుకున్నా పైగా మల్లాది గారు త్వరపరిచారంటే అది సామాన్య విషయం కాదు. అందున స్వరాలు, కఠినమైనటువంటి పదాలు, తర్వాత రాగాలాపన, మధ్యలో తాళం కూడా కొంచెం కఠినమైందే. అన్నీ తీసుకున్నా కూడా ఎక్కడ అదేమి చూపకుండా చక్కగా పాడారు. అద్భుతం. మేడం గారు చెప్పినట్టు ఫెంటాస్టిక్.